ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 67तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तावत् अस्माभिः अत्वसन्तस्य चाधातोः इति सूत्रे सैद्धान्तिकाः विचाराः उक्ताः ये तेषां विषये चर्चा कृता। तत्र यद्यपि अत्वसन्तस्य चाधातोः इत्यस्य अस्माभिः धीमान् धीमन्तौ धीमन्तः इति उदाहरणानि पूर्वं साधितानि, तदनन्तरं तत्र धातोः अपि अत्वन्तस्य दीर्घः प्रकृते भवति। अधातोः इति पदग्रहणसामर्थ्यात्, तस्मात् गोमन्तम् इच्छति गोमानि वाचरति इत्यस्मिन् अर्थे तत्र गोमान् गोमन्तौ गोमन्तः इति नाम दीर्घयुक्तानि रूपाणि साधितानि। वस्तुतः दीर्घः नाम सौ परतः एव दीर्घयुक्तं रूपं साधितं। तत्रैव प्रसङ्गानुरोधेन उगिदचाम् इति सूत्रे अचग्रहणं नियमार्थं भवति। कः सः नियमः? धातोः चेत् उगिदकार्यं तर्हि अञ्चतेः एव तेन अन्यः उगित् धातुः यदि कोऽपि अस्ति स्रत् ध्वत् इत्यादि, तस्य तु न भवति दीर्घः, तस्य न भवति नुमागमः इति भावः। अन्यथा स्रन्त ध्वन्त इत्यादीनि अनिष्टानि रूपाणि भवन्ति। ततः अधातोः इति तु अधातुभूतपूर्वस्यापि नुमर्थं नाम उगिदचाम् इत्यादि सूत्रे। इदानीम् उचितं स्थलम् अत्र दृष्ट्वा उगिदचाम् इत्यस्य सूत्रस्य अन्यानि अपि रहस्यानि अथवा तत्र विद्यमानानि यानि दलानि अथवा पदानि वर्तन्ते तेषां विषये अपि अत्र कथयन् अस्ति ग्रन्थकारः। ततः तदेव नाम गोमान् गोमन्तौ गोमन्तः इत्यादीनि रूपाणि तत्र सिद्ध्यन्ति। तदनन्तरं भवच्छब्दविषये अस्माभिः पठितं। भातेर्डवतुः इति सूत्रम् औणादिकं पठितं। भाधातोः डवतु प्रत्यये सति भवान् भवन्तौ भवन्तः इत्यादीनि रूपाणि भवन्ति, तानि च साधितानि। तत्र विशेषः अयं दृष्टः यत् डवतु प्रत्ययान्तं यत् प्रातिपदिकं वर्तते भवति इति, तत्र अत्वसन्तस्य चाधातोः इत्यनेन दीर्घो भवति, भवान् भवन्तौ भवन्तः। परन्तु अत्वन्तं यन्नास्ति भवच्छब्दः, अत्वन्तं भवच्छब्दः कदा न भवति इति चेत् शत्रुप्रत्ययान्तता यदा तस्य भवति तदा। अतः तत्र उक्तं शत्रन्तस्य तु अत्वन्तत्वाभावात् न दीर्घः। तत्र तु अत्वन्तत्वाभावः वर्तते, अतः दीर्घः न भवति। तत्र भवन् भवन्तौ भवन्तः, भवतीति भवन् पश्यन्तु, यतोहि लटः स्थाने खलु शत्रुप्रत्ययः विधीयते, अतः भवति इति भवन्। नाम लटः यः अर्थः, लट् कर्तृर्थे विधीयते सम्यक्, तर्हि प्रकृते भवन् इत्यत्रापि कर्तृर्थः गम्यते, यतोहि लटः स्थाने प्रकृते तत्र शत्रुप्रत्ययः विहितः वर्तते। विस्तरेण वयम् इतोपि तिङन्तेषु लकाराणाम् अर्थान् द्रक्ष्यामः। तदनन्तरं तत्र दाधातोः शत्रन्तः यः प्रयोगः ददत् इति वर्तते, तत्र नुमागमः न भवति। तदर्थं काचित् पूर्वयोजना ग्रन्थकारेण क्रियमाणा वर्तते। तत्र नुमः निषेधः नाभ्यस्ताच्छतुः इति वक्ष्यमाणेन सूत्रेण तत्र वक्ष्यते।
परन्तु तदर्थम् अभ्यस्तं नाम किम् इति ज्ञानम् अपेक्षितम् इति कृत्वा उभे अभ्यस्तम् इति सूत्रम् आदौ तदर्थम् अस्माभिः तत्र पठितम्। तत्र उभे अभ्यस्तम् इत्येतस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। षाष्ठद्वित्वप्रकरणे ये द्वे विहिते ते उभे समुदिते अभ्यस्तसंज्ञे स्तः। नाम षष्ठाध्याये यद्वित्वप्रकरणमुक्तम् आरम्भे एव तत्रापि एकाचो द्वे प्रथमस्य इत्यतः आरभ्य तत्र ये द्वे विहिते ते उभे समुदिते। नाम उभयोः द्वयोः अभ्यस्तसंज्ञा भवति, न तु एकैकस्य पृथक् पृथक् अभ्यस्तसंज्ञा तत्र भवति। यतोहि तथा पृथक् पृथक् एकैकस्यापि अभ्यस्तसंज्ञा नापेक्षिता, अन्यथा तत्र अभ्यस्तानामादिः इत्यादीनाम् इति सूत्रेण अनपेक्षितस्थले तत्र उदात्तत्वं भवति नेनि जत् इत्यादिषु प्रयोगेषु इत्यपि तत्र अस्माभिः दृष्टं। नाम विशिष्टः सूत्रार्थः यः तत्र कृतः उभे इति पदनिवेशद्वारा यः तत्र उभे समुदिते इत्यादृशः इति एतादृशः यः अर्थः तत्र कृतः अथवा यः दृष्टः अस्माभिः, एवं खलु, तस्यापि अस्माभिः तत्र स्पष्टता प्राप्ता। एतावान् विषयः गते पाठे पठितः। अयं च पाठः अस्माकं क्रमे प्रकरणस्यास्य तत्र सप्तषष्टितमः पाठः प्रवृत्तः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे अष्टषष्टितमः पाठः अथवा अष्टाषष्टितमः पाठः आरब्धो भवति, अथवा अष्टषष्टः पाठः अष्टाषष्टो वा पाठः आरब्धो भवति। भवतु। इत्थं सङ्ख्यायाः अभ्यासार्थं स्मारणार्थं च मया मध्ये मध्ये उच्यते। यत्र पाठानां संख्या अधिका गच्छति वयं तद्विषये तद्धितेषु पठिष्यामः एव इति उक्तमेव अस्ति। भवतु नाम अग्रे सूत्रमस्ति। गतपाठस्य अन्त्यव्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः पठिताः। उभे ग्रहणं समुदायप्रतिपत्त्यर्थं द्वे इत्यनेन च षष्ठाध्यायविहितमेव द्वित्वं विवक्षितम् अनन्तरस्य विधिर्वा प्रतिषेधो वा इति न्यायात् तदाह षाष्ठेत्यादिना समुदितेति किं नेनि जदित्यत्र प्रत्येकम् अभ्यस्तसंज्ञायाम् अभ्यस्तानामादिः इत्युदात्तः प्रत्येकं स्यात् इति। इतः अग्रे अधुना पश्यामः। सूत्रं वर्तते अग्रे नाभ्यस्तात् छतुः इत्यस्ति। सम्यक् सूत्रे कति पदानि सन्ति इति पदपरिचयम् एकवारं प्राप्नुमः। तत्र न इति प्रथमं पदं वर्तते, अव्ययपदं वर्तते इदं। ततः अभ्यस्तात् इति पञ्चमी विभक्तेः एकवचनान्तं वर्तते। सम्यक्। तदनन्तरं शतुः इति षष्ठीविभक्तेः एकवचनान्तं वर्तते। शतुः इत्यत्र शतृ इति ऋकारान्तः भवति शब्दः मूलतः। यथा पितृपितुः मातृमातुः तद्वत् शतृशतुः ऋकारान्तानां च शब्दानां व्यवस्था तत्र पुल्लिङ्गे अस्माभिः पूर्वं पठिता वर्तते। तद्वदेव अत्रापि कार्यं वर्तते। स्त्रीलिङ्गे अपि दृष्टा एव, यतोहि अजन्तस्त्रीलिङ्गप्रकरणमपि अस्माभिः पठितं वर्तते। भवतु। व्याख्याता किं कथयति इति पश्यामः। इदितो नुं धातोः इत्यतः नुमित्यनुवर्तते। सम्यक्। अस्मिन्नेव क्रमे तत्सूत्रमपि वर्तते अतः कृत्वा। तदाह अभ्यस्तादित्यादिना
सूत्रार्थः वर्तते मूले। अभ्यस्तात् परस्य शतुः नुम् न स्यात् इति। एवं खलु अभ्यस्तसंज्ञा कस्य भवति इति अस्माभिः ज्ञातं। शाष्टद्वित्वप्रकरणे समुदितयोः उभयोः अपि प्राप्तद्वित्वयोः नाम पूर्वोत्तरखण्डयोः नाम समग्रस्यापि द्वित्वभागस्य अभ्यस्तसंज्ञा भवति इति अस्माभिः ज्ञातं वर्तते। अपि च वयं ददत् एतावत् पर्यन्तमपि रूपं साधितवन्तः स्मः। तस्य प्रक्रिया अपि अत्र स्मर्तव्या। ददत् इति कथं लब्धं वर्तते? ददत् इति समुदाये अभ्यस्तसंज्ञकं किं वर्तते? कियान् भागः तत्र अभ्यस्तसंज्ञकः वर्तते? सम्यक् अस्तु। तर्हि सूत्रार्थः दृष्टः। अस्य सूत्रार्थः नाभ्यस्तात् शतुः इत्यस्य अभ्यस्तात् परस्य शतुः नुम् न स्यात्। अभ्यस्तात् परतः यः शत्रुप्रत्ययः तस्य नुमागमः न भवति इति। एवं खलु। तर्हि तत्र सूत्रार्थः पठितः। इदानीं रूपमस्ति अग्रे ददत् इति। कथयति ददत् शब्दात् सुः प्रथमाविभक्तेः एकवचने सुप्रत्ययः भवति। हल्ङ्यादिलोपः। एवं खलु। हल्ङ्याभ्यो दीर्घातुषु तिस्पृक्तं हल्। किमवशिष्टं? ददत् इत्येव अवशिष्टं। सम्यक्। कथयति नाभ्यस्तात् शतुः इति निषेधात्। तेन निषेधः उच्यते। कस्य? नुमः। परन्तु नुम् केन प्राप्तः भवति तत् कथयति उगिदजाम् इति नुम्ना नाम उगिदजां सर्वनामस्थाने अधातोः अत्र उगिदन्तत्वं वर्तते एव। एवं खलु। किञ्च दा इति धातुः स्यात्, शत्रन्तं तु धातुः नास्ति अत्र। एवं खलु। अतः नुम् अत्र प्राप्तं भवत्येव। नुम् यदि स्यात् तर्हि यथा भवन् इति रूपं साधितम् अथवा पठन् लिखन् गच्छन् इति इमानि च रूपाणि भवन्ति। तद्वत् ददन् इत्यपि रूपं स्यात्। परन्तु तत्तु न भवति। अतः प्रकृते उगिदजाम् इत्यनेन नुम् न भवति। केन? कुतः? नाभ्यस्तात् शतुः। अभ्यस्तात् परतः शतुः नुम् न। तर्हि ददत् इत्यत्र अभ्यस्तसंज्ञकः भागः कः? ददा। यतोहि तदेव द्वित्वसमुदायः सः। द्वित्वानन्तरं लब्धः कश्चन पूर्वोत्तरखण्डरूपः समुदायः सः। वा न वा? अतः तत्र तस्मात् परतः यः शतु नाम शत्रुप्रत्ययः तस्य नुम् न भवति तावदेव। ददत् इति तथैव तिष्ठति। कथयति अत्वन्तत्वाभावाच्च न दीर्घः इति भावः। नाम ददत् इत्यस्य अत्वन्तत्वं नास्ति। अतः अत्वसन्तस्य च धातोः इत्यनेन दीर्घः भवति इत्यपि न शङ्कनीयं। ददात् भवान् इतिवत् ददात् इति न भवति। अपि तु शत्रन्त भवत् इति शब्दवत् ददत् इत्येव भवति। तत्र नुम् भवति भवन् इति पुंसि लभ्यते। प्रकृते नुम् पुल्लिङ्गे अपि न भवति। तस्य निषेधः उक्तः। अतः तत्र ददत् इत्येव रूपं भवति। सम्यक्। मूले तत्र ददत् ददद् ददतौ ददतः इति प्रथमा विभक्तिः प्रदत्ता अस्ति। अन्यानि रूपाणि अस्माभिः तत्र तत्र स्वयमेव अवगन्तुं शक्यानि। नुमः प्रसङ्गस्तु नास्ति। तर्हि प्रथमा मूले प्रदत्ता वर्तते। सम्बोधनप्रथमा कथं? हे ददत्, हे ददद्, हे दददौ, हे ददतः। द्विवचने हे ददतौ, बहुवचने हे ददतः इति। एवं रूपाणि। भेदो नास्ति प्रथमायां सम्बोधने च। द्वितीयातः आरभ्य भेदः लक्ष्यते।
ददतं ददतौ ददतः इति द्वितीया। सम्यक्। तृतीया ददता ददद्भ्यां ददद्भिः। सम्यक्। अजादिः विभक्तिः यदा परतः वर्तते तदा भसौन्या भवति, भसौन्यत्वात् जष्ट्वादिकं च तत्र न भवति इति भावः। सम्यक्। चतुर्थी ददते ददद्भ्यां ददद्भ्यः पञ्चमी, ददतः ददद्भ्यां ददद्भ्यः षष्ठी, ददतः ददतोः ददतां सप्तमी, ददति ददतोः ददत्सु इत्येवं रीत्या तत्र ददत् शब्दस्य रूपाणि अस्माभिः अवलोक्यन्ते। सम्यक्। अग्रे कथयति। जक्षत् इत्यादिषु इत्यादीनि रूपाणि साधनीयानि वर्तन्ते। जक्षत् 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 जक्षद् जक्षदौ जक्षतः। नाम तत्रापि नुं न भविष्यति। एवं खलु। तत्रापि नाभ्यस्ताच्छतुः इत्यनेन नुमः निषेधः वक्तव्यः। परन्तु तदर्थम् अभ्यस्तसंज्ञा अपेक्षिता, सा च उभय अभ्यस्तम् इत्यनेन न भवति, यतोहि तत्र द्वित्वप्रसङ्गः नास्ति जक्षत् इत्यादिषु। अतः अभ्यस्तसंज्ञा भवतु, तदर्थम् अत्र अग्रे सूत्रं वक्ष्यते। परन्तु ततः पूर्वं जक्षत् इत्यस्य रूपस्य सिद्ध्यर्थं तत्र आदौ प्रतिपादनं कुर्वन्नस्ति ग्रन्थकारः। नाम तत्र कः धातुः का च प्रकृतिः इति। सम्यक्। कथयति। जक्षभक्षणहसनयोः इति अस्ति। नाम जक्षधातुः कश्चन वर्तते, भक्षणहसनाद्यर्थकः वर्तते। सम्यक्। एवमेव जागृनिद्राक्षये अयमपि कश्चन धातुः वर्तते, जागरणार्थे इत्यर्थः। निद्राक्षयो नाम निद्रायाः क्षयः अथवा जागरणम्। अग्रे दरिद्रा दुर्गतौ इत्यपि कश्चन धातुः वर्तते। चकास्रुदीप्तौ इत्यपि कश्चन धातुः वर्तते, अयं रुदित वर्तते। जागृति धातुः रुदित नास्ति, अयं ऋकारान्तः अस्ति। सम्यक्। शासु अनुशिष्टौ अयम् उदित वर्तते। दीधीं दीप्ति देवनयोः अयं ङित् वर्तते। वेवीं वेतिना तुल्ये अयमपि ङित् वर्तते। इति सप्तधातवः अदादौ पठिताः लुग्विकरणाः। एवं खलु। जक्ष जागृ दरिद्रा चकास्र शासु दीधीं वेवीं। सम्यक्। अदादिगणः सूत्रकारेण गणपाठः रचितः, वयं जानीमः। धातुपाठः रचितः, तस्मिन् धातुपाठे अवान्तरगणाः वर्तन्ते। तत्र च अदादिगणः एकः वर्तते। तत्र इमे जक्षादयः धातवः पठिताः वर्तन्ते। सम्यक्। कथयति। तेभ्यः लटः शत्रादेशे, नाम एतेभ्यः सर्वेभ्यः अपि लट् लकारः, तस्य स्थाने शत्रु इति आदेशः। तन्नाम तत्र शत्रु इति आदेशः केन इति चेत् लटश्शतृशानचाप प्रथमासमानाधिकरणे इत्यनेन। यतोहि लटः स्थाने एव शत्रु आदेशः वर्तते इति भवति इति वयं पुनः पुनः शृण्वन्तः स्मः। विस्तरेण तु कृदन्तेषु तत् सूत्रं पठिष्यते इत्युक्तमेव। सम्यक्। कथयति। शत्रादेशे सुप्लुकि सुबुत्पत्तौ नाभ्यस्ताच्छतु इति
आमां किमुक्तं पूर्वम् एते सप्तधातवः अदादौ पठिता लुग्विकरणः। लुग्विकरणः नाम अदादिगणे मूलतः शप् इत्येव विकरणप्रत्ययः भवति, परन्तु तस्य स्थाने लुक्, तस्य लुक् भवति। सूत्रमस्ति अदिप्रभृतिभ्यः शपः, तच्च सूत्रम् अस्माभिः अग्रे पठिष्यते। अतः शपः लुक् भवति इति कृत्वा अदादिगणस्य कृते वयं शब्विकरणः गणः अयम् इति न कथयामः, परन्तु लुग्विकरणः इत्येव कथयामः, यतोहि शप् तु भ्वादौ तिष्ठति। अतः लुग् विकरणः अदादिगणः नामान्तरेण विधीयते। विकरणः च कः भवति इत्यपि वयं विस्तरेण यद्यपि अग्रे ज्ञास्यामः, तथापि धातोः प्रत्ययस्य च मध्ये तत्र नाम धातोः तिङां च मध्ये अथवा तिङां स्थाने ये आदेशः लकाराणां स्थाने यः आदेशः विहितः भवति तन्मध्ये प्रत्ययान्तरं यद्धातोः विधीयते तद् विकरणप्रत्ययः, सः विकरणप्रत्ययः भवति। तद्विषये वयम् अग्रे ज्ञास्यामः। अस्माकम् आधारभूतं सामान्यज्ञानं च तत्र स्यादेव। अस्तु, कथयति तेभ्यः लटः शत्रादेशे नाम एते ये जक्ष इत्यादयः धातवः पठिताः, तेभ्यः लटपति शत्रादेशे शब्लुकि नाम तद् अदिप्रभृतिभ्यः शपः नाम शब्विकरणप्रत्ययः आगच्छति सर्वत्र। यथा उदाहरणाय जक्ष शप् शतृ, जागृ शप् शतृ इत्येवं रीत्या सर्वत्रापि। परन्तु अदिप्रभृतिभ्यः शपः इत्यनेन शपः लुक् भवति। कथयति सुबुत्पत्तौ, सर्वत्र सुपुत्पत्तिं कुर्मः। जक्षि, जक्ष इत्यत्र अकारः अनुनासिकः, जक्ष इत्येव अवशिष्यते। जक्ष अपि च जक्ष अत्सु, जागृ अत्सु, दरिद्रा अत्सु, चकास्र अत्सु, चकास अत्सु, शास अत्सु, दीधी अत्सु, वेवी अत्सु, एवं रीत्या सर्वत्रापि सुबुत्पत्तिः जायते इति व्याख्याता कथयन्नस्ति। मूले तु कति धातवः गृहीताः इति द्रक्ष्यामः। अस्तु, यद्यपि वयं तान्तेषु स्मः, नाम तकारान्तान् वयं पठन्तः स्मः, अतः तत्र शत्रन्ततया सर्वेषां तकारान्तत्वं तु भवितुमेव अर्हति। सम्यक्, यावन्तः धातवः सन्ति तेभ्यः शत्रुप्रत्ययः यदि विहितः, नाम यत्र शत्रुप्रत्ययस्य योग्यता अस्ति तत्र, तर्हि पश्यन्तु कति शब्दाः अपरिमिताः इव तकारान्ताः लब्धाः भविष्यन्ति। पठत, गच्छत, क्रीडत, खादत, उत्तिष्ठत, एवं रीत्या। अस्तु, कथयति सुबुत्पत्तौ नाभ्यस्ताच्छतुः इति निषेधः इष्यते। नाम अत्रापि एभ्योऽपि तत्र नुं नेष्यते। उग्दिचां सर्वनामस्थाने अधातोः इत्यनेन सूत्रेण प्रकृते नुं नापेक्षितः नुम्। तस्य च कथं सम्भवः, नाम तस्य निषेधस्य, नुमः निषेधस्य कथं सम्भवः इति चेत् तत्र नाभ्यस्ताच्छतुः इत्यस्य प्रवृत्तिः तत्र अपेक्षिता। कथयति अभ्यस्तसंज्ञायाश्च द्वित्वनिबन्धनत्वात् इह अप्राप्तौ इदमारभ्यते। नाम अभ्यस्तसंज्ञा या वर्तते सा तु द्वित्वम् अपेक्षते, एवं खलु वा न वा? अभ्यस्तसंज्ञा तु द्वित्वमपेक्षते, यत् उभयभ्यस्तं, नाम एतावत् पर्यन्तम् अस्माभिः यत्किमपि ज्ञातम् अभ्यस्तसंज्ञाविषये तदर्थं तु द्वित्वमपेक्षितं। षाष्ठद्वित्वप्रकरणे ये द्वे विहिते ते उभे समुदिते अभ्यस्तसंज्ञे स्तः इति खलु उक्तम्। अतः तत्र नाम कथं वा अस्माभिः
अत्र द्वित्वमेव न कृतं वर्तते। अदादिगणे तु द्वित्वं न भवति। कथञ्चिदपि अदादिगणे द्वित्वं न भवति, यथा जुहोत्यादिगणे भवति। श्लौ परतः यथा दा इति धातौ ददत् इत्यत्र कृतं द्वित्वं, तद्वत् अत्र। अतः द्वित्वनिबन्धनात् इह अप्राप्तौ, नाम अत्र अभ्यस्तसंज्ञा अप्राप्ता। अतः अप्राप्तौ इदम् आरभ्यते, नाम इदं सूत्रं तत्र आरभ्यते। सूत्रं किं वर्तते? तच्च एवं जक्षित्यादयः षट् इत्यस्ति। तत्र सूत्रे सूत्रस्य पदविभागः आदौ कर्तव्यः। सूत्रे जक्ष इति एकं पदं वर्तते। तत् प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। इत्यादयः इति द्वितीयं पदं भवति। इदमपि प्रथमान्तं भवति, प्रथमाविभक्तेः बहुवचनान्तं भवति। सद्यः एवं स्वीकुर्मः। कश्चन विशेषः यदि स्यात् व्याख्यात्रा वक्ष्यते। षट् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। अतः जक्ष इत्यादयः षट्, इमानि त्रीणि पदानि अत्र श्रोतुं शक्यन्ते। एवं किल? व्याख्याता किं कथयति पश्यामः। अभ्यस्तम् इति अनुवृत्तं बहुवचनान्ततया विपरिणम्यते। कुतः? उभे अभ्यस्तं, तस्मात् तस्य अनुवर्तनम् आयाति। कथयति तत्र जक्षितिः आदिः येषाम् इति तद्गुणसंविज्ञानबहुव्रीहौ एति इति दृश्यते अग्रे, परन्तु इति स्यात् इति चिन्तयामि। कथयति बहुव्रीहौ इति जक्षधातुम् आरभ्य षण्णामेव ग्रहणं स्यात् इति। एवं खलु? नाम बहुव्रीहौ एति इति मम सविधे पाठः कश्चन अत्र विकृतः अस्ति, कदाचित् भवतां सविधेपि स्यादयं पाठः। एति इति तु नास्ति, प्रायः इति इत्येव स्यात्। एवं किल? तथापि अत्र पाठभेदः एकवारं द्रष्टव्यः। क्षणमेकं पश्यामि। आम्, अत्र पाठभेदः दृष्टः गोपालदत्तपाण्डेवर्यैः। यत् या बालमनोरमा प्रकाशिता वर्तते, नाम या बालमनोरमा तेषां हिन्दी टीकया सह दृश्यते, तत्र स्फुटतया वर्तते सति इति अस्ति। एति अथवा इति नास्ति, इदं सति इति वर्तते। अतः पुनः वयम् एकवारं पङ्क्तिं पठामः। कथयति तत्र जक्षितिः आदिः येषाम् इति तद्गुणसंविज्ञानबहुव्रीहौ सति। एवं खलु? जक्षधातुम् आरभ्य तद्गुणसंविज्ञानबहुव्रीहिः अतद्गुणसंविज्ञानबहुव्रीहिः च इत्येतस्मिन् विषये अस्माभिः सर्वादीनि सर्वनामानि इत्यत्र पठितं भवन्तः स्मरेयुः। एवं खलु? तत्र तदेव तन्नाम अन्यपदार्थस्य, नाम तद्गुण तस्य अन्यपदार्थस्य गुणाः नाम विशेषणानि, नाम वर्तिपदार्थरूपाणि, तेषां संविज्ञानम् अर्थात् क्रियान्वयितया ज्ञानं न विद्यते यस्य बहुव्रीहेः सः अतद्गुणसंविज्ञानबहुव्रीहिः। सम्यक्। अस्य विपरीतं तद्गुणसंविज्ञानबहुव्रीहिः भवति, नाम अन्यपदार्थस्य नाम गुणाः अर्थात् विशेषणानि अथवा वर्तिपदार्थरूपाणि, तेषां संविज्ञानं क्रियान्वयितया ज्ञानम् इत्यर्थः। विद्यते यस्य बहुव्रीहेः सः
तद्गुणसंविज्ञानो बहुव्रीहिः इति सर्वादीनि सर्वनामानि इत्यत्र अस्माभिः श्रुतम्। अधुनापि शृण्वन्तः स्मः। अग्रिमप्रकरणेषु अपि तत्र बहुव्रीहेः एतत् प्रकारद्वयविषये चर्चा जायमाना भविष्यति। अस्तु, कथयति जक्षितिः आदिः येषाम् इति बहुव्रीहौ सति जक्षधातुम् आरभ्य षण्णाम् एव ग्रहणं स्यात्। एवं खलु? जक्ष इति धातुः अपि तत्र बहुव्रीहौ अन्तर्भवेत्, अन्यपदार्थे अन्तर्भवेत्, यथा सर्वादीनि इत्यत्र तद्वत्। तथा चेत् जक्षधातोः अपि परिगणनं भविष्यति, किञ्च जक्षधातोः आरभ्य षट् ये वर्तन्ते तेषामेव अत्र ग्रहणं भविष्यति। ते के? जक्ष, जागृ, दरिद्र, चकास्र, शासु, दीधीं। परन्तु सप्तमः यः वर्तते तस्य न स्यात्, तदेव कथयति। वेविङो न स्यात्, वेविङ् यः वर्तते तस्य न स्यात्। सम्यक्। अतः अपेक्षितस्तु सोऽपि, परन्तु तस्यापि अभ्यस्तसंज्ञा अपेक्षिता। कथयति अतद्गुणसंविज्ञानबहुव्रीहौ तु, यदि अतद्गुणसंविज्ञानबहुव्रीहिः स्वीक्रियेत तर्हि जक्ष इति अन्यपदार्थकोटौ न प्रविशति। एवं खलु? नाम तस्य अग्रे विद्यमानाः ये सन्ति षट्, तेषु अन्तर्भावः न भविष्यति। कथयति जागृ इत्यारभ्य षण्णां ग्रहणं स्यात्। जागृ इत्यारभ्य षण्णां ग्रहणं भवेत्, न तु जक्षेः। एवं खलु? जक्षधातोः तु ग्रहणं तर्हि न भविष्यति, परन्तु तस्यापि ग्रहणमपेक्षितम्। अतः प्रकृते तद्गुणसंविज्ञानबहुव्रीहिं स्वीकुर्मः यदि, क्व जक्षिति। एवं खलु? जक्षितिः आदिः येषाम्। अतः व्याचष्टे, नाम अतः तत्र व्याख्यानं क्रियते। नाम प्रकृते जक्षित्यादयः इत्येकपदे स्वीकारे एव एवं रीत्या दोषाः भवन्ति इति भावः। नाम एकपदमेव स्वीकार्यं चेत् तत्र कश्चन समासः खलु वक्तव्यः। तर्हि समासः नाम बहुव्रीहिः खलु वक्तव्यः। बहुव्रीहौ अपि का कोटिः बहुव्रीहेः वक्तव्या इति चेत् तद्गुणसंविज्ञानबहुव्रीहिः इति वा अतद्गुणसंविज्ञानबहुव्रीहिः इति वा इति चेत् तद्गुणसंविज्ञानबहुव्रीहिः इति स्वीकृतश्चेत् जक्षसहिताः षडेव गृहीष्यन्ते, वेविङ् इति सप्तमः न गृहीष्यते। अतद्गुणसंविज्ञानबहुव्रीहिः यदि गृहीतः तर्हि जक्ष इति त्यक्तः भविष्यति। जागृ इत्यतः आरभ्य ये वर्तन्ते षट् इति ते एव गृहीष्यन्ते, गृहीताः भविष्यन्ति वा। अतः विशिष्टः कश्चन अत्र अर्थः अपेक्षितः, तदेव कथयति अतो व्याचष्टे। नाम अतः अत्र व्याख्यानं करोति। किं करोति? षड्धातवः अन्ये जक्षितिश्च सप्तमः इति सूत्रार्थः उच्यते। तत्र मूले पश्यामः। षड्धातवः अन्ये, एवं खलु? जक्षितिश्च सप्तमः, एते अभ्यस्तसंज्ञाः स्युः। आहत्य सप्तधातवः अत्र परिगणिताः, किञ्च षट् इति यत् सूत्रे पठितं तत् संख्यावाचकं, न तु षणान्ता षट् इति षट् संज्ञा विधायकं पदं। सम्यक्, तत्रापि किञ्चित् अस्माभिः अवधानं कर्तव्यम्। सम्यक् कथयति सूत्रार्थमेतौ अवधानेन पश्यन्तु। षड्धातवः अन्ये, कस्मात् अन्ये? जक्ष इत्यस्मात् अन्ये। जक्षितिश्च, नाम प्रथमः यः जक्ष इति, एते आहत्य ये सप्त वर्तन्ते। कथयति जक्षितिश्च सप्तमः
नाम गणनायां सः प्रथमोऽपि भवितुमर्हति सप्तमोऽपि भवितुमर्हति, परन्तु सूत्रार्थानुसारं षड् अत्र एके धातवः ग्राह्यः, सप्तमः अत्र जक्ष इति स्वयं ग्राह्यः, जक्ष इति ग्राह्यः यः एतेषु प्रथमतया प्रथमस्थाने तिष्ठति इति भावः। एते अभ्यस्तसंज्ञाः स्युः, नाम एतेषाम् अभ्यस्तसंज्ञा भवति इति भावः। एवं खलु कथयति अत्र विवरणवाक्ये जक्षितिरिति स्थिपानिर्देशः। एवम् एवम् एवं पश्यन्तु, जक्षितिश्च इति। तर्हि जक्षित्यादयः, जक्षिति आदयः मूले तर्हि पदरहस्यं जायते। अत्र सूत्रं यद् वर्तते मूलतः जक्षिति आदयः, तत्र जक्ष इति आदयः इति वा अथवा जक्षिति इति स्थिपानिर्देशः वर्तते वा, ततः आदयः इति पठितं। पश्यामः अग्रे वदेत् कदाचित्। कथयति विवरणवाक्यं नाम सूत्रार्थः यः कृतः, किं षड्धातवः अन्ये जक्षितिश्च, तदेव इतिश्च इति कथं भवेत् यदि इति तत्र अव्ययं स्यात्। अतः जक्षितिः इति स्थिपानिर्देशः दृश्यते विवरणवाक्ये। मूले तु तथा न वक्तुं शक्यते तावता, पश्यामः। अस्तु, तर्हि जक्षितिश्च नाम तद् स्थिपानिर्देशः इत्युक्तं जक्षधातुः इत्यर्थः। नाम सूत्रार्थे जक्षितिः इति यत् प्रयुक्तं तत्र सः स्थिपानिर्देशः वर्तते, अथ जक्षधातुः तेन इष्टः विवक्षितः वर्तते इत्यर्थः। सम्यक् कथयति रुधादिभ्यः सार्वधातुके इति इडागमे रूपं, नाम जक्षधातोः स्थिप् प्रत्ययः क्रियते, तस्य ति अवशिष्यते, स्थिप् च धातूनां निर्देशाय उपयुज्यते इत्यपि वयं जानीमः। तत्र रुधादिभ्यः सार्वधातुके इत्यनेन इडागमः भवति जक्ष इ ति, जक्षिति। सम्यक् कथयति अस्माकं या जिज्ञासा उत्पन्ना आसीत् तस्याः जिज्ञासायाः समाधानं करोति। सूत्रे जक्ष इति पृथक् पदं, तत्र मम पुस्तके पकारः लुप्तः वर्तते, ऋवर्णात् प्राक्तनः, अतः सः अपि तत्र योजनीयः। सम्यक् अधुना स्पष्टता कृता व्याख्यात्रा। किं नाम जक्ष इति पृथक् पदं, जक्ष इति तु पृथक्तया पदं वर्तते सूत्रे। इति न जक्षिः परामृश्यते। जक्ष एतदनन्तरं यः इति शब्दः वर्तते तेन जक्ष इति, नाम जक्ष इति यः धातुः वर्तते तस्य परामर्शः क्रियते इति भावः। सम्यक् तर्हि इत्यादयः इति पृथक् पदं यद् वर्तते तत्र विग्रहः कथं, तद्विषये कथयति इति आदिः येषाम् इति अतद्गुणसंविज्ञानबहुव्रीहिः। इत्यादयः इत्यत्र अतद्गुणसंविज्ञानबहुव्रीहिः वर्तते, अन्यथा इति इत्यस्यापि अन्तर्भावः जक्षित्यादिषु स्यात्। सम्यक् इति आदिः येषाम् इति अतद्गुणसंविज्ञानबहुव्रीहिः इत्युक्तं। कथयति ततश्च इत्यादयः षट् इत्यनेन जक्षधातोः अन्येन, इत्यादयः षट् इति यत् सूत्रे वर्तते खलु, इत्यादयः षट्, एतावता सूत्रस्य भागेन इत्यादयः षट् इत्यनेन जक्षधातोः अन्येन, जक्षधातोः अन्ये सन्ति ये के जागृ इत्यादयः, तदेव कथयति जागृ इत्यारभ्य षड् धातवः विवक्षिताः। सम्यक् आहत्य षड् धातवः अत्र विवक्षिताः भवन्ति। अग्रे उच्यते चशब्दः अध्याहार्यः।
च शब्दः यः वर्तते तस्य तु अध्याहारः कर्तव्यः। सूत्रार्थे दृश्यते खलु जक्षितिश्च इति कथयति। एवञ्च जक्षधातुश्च जागृधातुमारभ्य षड्धातवश्च इत्येवं सप्तधातवः अभ्यस्तसंज्ञकाः स्युः इति फलति इत्यर्थः। नाम एवं रीत्या सूत्रार्थः अत्र अवगन्तव्यः भोः। एतादृशं च व्याख्यानं वयं स्वतन्त्राः सन्तः न कुर्वन्तः स्मः, परन्तु कथयति तदिदं भाष्ये स्पष्टम्। एतत् सर्वमपि भाष्ये स्पष्टं वर्तते। भाष्ये उक्तं सिद्धान्तं पुरस्कृत्य वयम् अत्र इत्थं चिन्तनं कुर्वन्तः स्मः। सम्यक्। अग्रे कथयति जक्षदिति नाम सूत्रार्थः ज्ञातः अधुना। तर्हि सर्वेषामपि तत्र अभ्यस्तसंज्ञा भवति जागृ इत्यतः आरभ्य वेवीङ् इति धातुं यावत्। कथयति अभ्यस्तत्वान्नुं निषेधः इति भावः। नाम अभ्यस्तसंज्ञा सम्पन्ना जक्ष अत् जक्षत्, अतः नुमः तत्र निषेधः भवति। एवं किल। अतः तत्र तदेव यथा ददत् इति शब्दस्य रूपाणि साधितानि खलु, तद्वद् अत्रापि सेत्स्यन्ति। जक्षत् जक्षद् नाम विकल्पेन चर्त्वं कृत्वा जक्षत् जक्षद् जक्षतौ जक्षतः जक्षतं जक्षतौ जक्षतः। एवं खलु। जक्षता जक्षद्भ्यां जक्षद्भिः जक्षते जक्षद्भ्यां जक्षद्भ्यः जक्षतः जक्षद्भ्यां जक्षद्भ्यः। षष्ठी जक्षतः जक्षतोः जक्षतां जक्षति जक्षतोः जक्षत्सु। हे जक्षत् हे जक्षद् हे जक्षतौ हे जक्षतः इति सम्बोधनमपि स्मर्तव्यम्। सम्यक्। मूलेऽपि जक्षत् जक्षद् जक्षतौ जक्षतः इति एवं रूपाणि दत्तानि। अग्रे कथयन्नस्ति एवं जाग्रत् दरिद्रत् शासत् चकासत्। एवं खलु। जाग्रत् जाग्रद् जाग्रतौ जाग्रतः हे जाग्रद् हे जाग्रत् हे जाग्रद् हे जाग्रतौ हे जाग्रतः। अग्रे कथं जाग्रतम् अत्र अवधानं कर्तव्यं। जागृ अत् यण् भवति। जागृ इत्यत्र यः ऋवर्णः वर्तते तस्य यण् भवति, जाग्रत् इति लभ्यते। सम्यक्। जाग्रतं जाग्रतौ जाग्रतः जाग्रता जाग्रद्भ्यां जाग्रद्भिः जाग्रते जाग्रद्भ्यां जाग्रद्भ्यः जाग्रतः जाग्रद्भ्यां जाग्रद्भ्यः जाग्रतः जाग्रतोः जाग्रतां जाग्रति। एवं खलु। जाग्रति जाग्रतोः जाग्रत्सु। एवं रीत्या रूपाणि। अग्रे किं दरिद्रत्। कथं दरिद्रत्। दरिद्रा अत्। एवं किल। प्रकृते दरिद्रा इत्यस्य आकारः क्व गतः नाम दरिद्रात् इति कुतः न जातः शत्रुप्रत्ययं विधाय। अतः दरिद्रा इति योऽयं धातुः तस्य आकारस्य लोपः अत्र द्रष्टव्यः। आतो धातोः इति भवेत् वा किमुच्यते। आकारान्तस्य धातोः लोपः भवति, भस्य लोपः भवति इत्युच्यते, न युज्यते। भस्य लोपः भवति। सम्यक् खलु। लटः शत्रु नाम प्रकृते नैव स्वादिषु शत्रुप्रत्ययः नान्त्र भवति खलु। अतः भत्तुं कथं भत्तुं नास्ति। आतो लोप इति च इति द्रष्टव्यं तर्हि। एवं किल। आतो लोप इति च किं कथयति। अजाद्योः आर्धधातुकयोः निदिटोः परयोः आतो लोपः स्यात्। मानव अजाद्योः आर्धधातुकयोः नाम अत्र शत्रुप्रत्ययः वर्तते, तस्य तु आर्धधातुकत्वं न भवति खलु।
इड्यजादौ नाम इटि अजादौ आर्धधातुके ङिति परतः आकारान्तस्य अङ्गस्य लोपः स्यात् अथवा अयं धातुः आदित् स्यात् इति वा तत्र द्रष्टव्यम्। एवं खलु आदित् यदि स्यात् तदर्थं तु धातुपाठः अपि एकवारं द्रष्टव्यः। कथं रूपाणि भवन्ति इति चेत् दरिद्रा इति अस्ति। दरिद्रा दुर्गतौ आदादिकः एव अयं गणः वर्तते। तत्र दरिद्रातिदरिद्रितः दरिद्रति, दरिद्रासि दरिद्रितः दरिद्र इत्यादीनि रूपाणि पठिष्यन्ते। आकारस्य तत्र लोपः नास्ति। यदि तर्हि दरिद्रत् इत्यत्र आकारः क्व गतः इत्येव जिज्ञासा अस्ति। टीकान्तरे आकारलोपविषये चर्चा न दृश्यते। एवं खलु। आम्, अत्र न च आतो धातोः इत्यस्य प्रवृत्तिः वर्तते, न च आतो लोप इति च इत्यस्य। अत्र श्नाभ्यस्तयोरातः इति सूत्रं द्रष्टव्यम्। श्ना अभ्यस्तयोः च यः आकारः वर्तते तयोः नाम श्ना इत्यस्य अभ्यस्तम् इत्यस्य च यः आकारः वर्तते तस्य आकारस्य लोपः भवति इति तस्य अर्थः। तच्च सूत्रम् अस्माभिः अग्रे पठिष्यते। सम्यक्। तर्हि तत्र दरिद्रा अत् इत्यवस्थायां श्नाभ्यस्तयोरातः इत्यनेन आ इत्यस्य लोपे सति दरिद्र अत् दरिद्रत् इति लभ्यते। सम्यक्। अत्रापि नुम् न भवति, अतः तदेव नाम दरिद्रत् दरिद्रद् दरिद्रतौ दरिद्रतः। हे दरिद्रत् हे दरिद्रद् हे दरिद्रतौ हे दरिद्रतः। दरिद्रतं दरिद्रतौ दरिद्रतः दरिद्रता दरिद्रद्भ्यां दरिद्रद्भ्यः दरिद्रते दरिद्रद्भ्यां दरिद्रद्भ्यः दरिद्रतः दरिद्रद्भ्यां दरिद्रद्भ्यः। षष्ठी दरिद्रतः दरिद्रतोः दरिद्रतां दरिद्रति दरिद्रतोः दरिद्रत्सु इत्येवम् अत्र रूपाणि इमानि भवन्ति। सम्यक्। ततः अग्रे उच्यते ननु नैव मूले किमुच्यते। मूले तु सर्वेषां अपि धातूनाम् एकमेकं रूपम् उच्यमानं वर्तते खलु। शासत् जक्ष जागृ दरिद्र त्रयः धातवः दृष्टाः शत्रन्तः। इदानीं शासत् शासु अनुशिष्टौ शासत् इति नास्ति खलु। न अस्ति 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 शासत् इति पूर्वम् अस्ति, चकास्र इति अनन्तरं वर्तते। नाम शास्त्र इति पूर्वं चकास्र इति अनन्तरं व्याख्यात्रा यत् पठितं धातुपाठस्तु द्रष्टव्यः। अस्तु, शास् धातोः शत्रुप्रत्ययः शासत्। अत्रापि रूपाणि तथैव शासत् शासद् शासतौ शासतः। हे शासत् हे शासद् हे शासतौ हे शासतः। एवं खलु। शासतं शासता शासते शासद्भ्यां शासतः शासद्भ्यां शासतः शासतोः शासतां शासति शासतोः शासत्सु। सर्वाणि रूपाणि न उक्तानि मया, कानिचन एव उक्तानि, नाम पूर्वदेव सन्ति खलु। अतः एवं चकास्रधातोः शत्रुप्रत्ययः अयं ऋदित् धातुः वर्तते। जागृ इति धातुवत् ऋकारान्तः नास्ति, परन्तु ऋदित् वर्तते, अर्थात् सकारान्तः वर्तते। एवं खलु। तर्हि तत्रापि चकास् अत् नाम शत्रुप्रत्ययः भवति। सर्वत्रापि नुमः निषेधः नाभ्यस्ताच्छतुः इत्यनेन, यतोहि उदिचां सर्वनामस्थाने इति न प्रवर्तते। अतः नाम तस्य निषेधः क्रियते, अतः न प्रवर्तते इति भावः। नाभ्यस्ताच्छतुः इत्यनेन च इति निषेधस्य च प्रवृत्तिः उभे अभ्यस्तम् इति सूत्रकारणादेव। सम्यक्। ततः
अग्रे कथयति। आम्, तर्हि चकासत् चकासद् चकासतौ चकासतः एवं खलु। हे चकासत् हे चकासदौ, द्वितीयायां चकासतं, तृतीया चकासता, चतुर्थी चकासते, चकासतः चकासतः चकासति, अन्यानि च रूपाणि पूर्ववदेव। एवं खलु। तर्हि कति पठिताः? जक्षत्, दरिद्रत्, शासत्, चकासत्। जाग्रत् इत्यपि जक्षत्, जाग्रत्, दरिद्रत्, शासत्, चकासत्, पञ्च पठिताः। सप्त इतोपि सन्ति खलु, क्षन्तव्यः, द्वौ इतोपि स्तः खलु। दीधीं वेवीं तत्र कश्चन विशेषः उच्यमानः वर्तते। व्याख्यात्र उच्यते ननु दीधी वेव्योः ङित्वात्, नाम उभयत्रापि ङकारः अनुबन्धः वर्तते, धातुद्वयमपि ङित् वर्तते। ङित्वात् अनुदात्तङितात्मनेपदमिति आत्मनेपदसंज्ञकः एव लटः शानजादेशः स्यात्। शत्रुवृत्तेस्तु न स्यादेव, शानजेव स्यात्। यतोहि अनुदात्तङितात्मनेपदमिति सूत्रमग्रे पठिष्यते। अनुदात्तेतः वर्तन्ते ये धातवः, ङितश्च वर्तन्ते ये धातवः, तेभ्यः धातुभ्यः लटः शानजादेशः भवति इति तत्र अर्थः उच्यते। एवं खलु कथयति। न तु शत्रादेशः इत्यत आह, किमाह, दीधीवेव्योरिति मूले पश्यन्तु। दीधीवेव्योः ङित्वे अपि छान्दसत्वात् व्यत्ययेन परस्मैपदम् इति। एवं खलु। नाम वेदेव अनयोः प्रयोगः वर्तते। कथयति व्याख्याता व्याख्याति अग्रे तां पङ्क्तिं। दीधीवेव्योः छन्दोमात्रविषयत्वं तिङन्ताधिकारे वक्ष्यते। अग्रे कथयिष्यामः वयं तिङन्ताधिकारं यदा पठिष्यामः। नाम छन्दसि एव एतौ धातु प्रयुज्येते। कथयति ततश्च व्यत्ययो बहुलमिति छान्दसं परस्मैपदं, नाम व्यत्ययद्वारा अत्र छान्दसं परस्मैपदं वक्तव्यं। व्यत्ययश्च नाम कः इति व्यत्ययो बहुलम् इति सूत्रपठनवेलायाम् अस्माभिः अग्रे अनुपदमेव ज्ञास्यते। एवं खलु। व्यत्ययद्वारा अपि यथा बहुलद्वारा अस्माभिः बहूनि कार्याणि साध्यन्ते, तद्वत् वेदे अयं व्यत्ययः वेदाय भवति विशेषेण। तत्र यथा यथं विकरणाः शबादयो विहिताः तेषां छन्दसि विषये बहुलं व्यत्ययो भवति। व्यतिगमनं व्यत्ययः, व्यतिहारः, विषयान्तरे विधानं, क्वचित् विकरणता क्वचित् त्रिवकरणता। तत्र व्यत्ययस्य प्रकाराः उक्ताः वर्तन्ते, ते च प्रकाराः तत्र अग्रे वक्ष्यन्ते। नाम व्यत्ययसामर्थ्यादपि एतादृशानि कार्याणि छन्दसि साध्यन्ते, तच्च वयम् अग्रे द्रक्ष्यामः। कथयति अतः शानज असम्भवात् शत्रादेश एव इत्यर्थः। नाम व्यत्ययसामर्थ्यात् प्रकृते शानच् न भवति, सति ङिति अपि शानच् न भवति। तत्र ङित्करणस्य प्रयोजनं भिन्नं भवितुमर्हति, तच्च अनुपदमेव अग्रे तिङन्तादिषु स्फुटीभविष्यति। सम्यक्। शत्रादेशः एव, नाम शत्रादेश एव अत्र भवति इति अर्थः। सम्यक्। अतः किं दीधि अत्, वेवी अत्, अत् अर्थात् शत्रुवृत्तयः केन लटशतशानचाव प्रथमासमानाधिकरणेन इत्यनेन। यण भवति दीध्यत् वेव्यत्। प्रकृते उदिजां सर्वनामस्थाने धातोः इत्यनेन सूत्रेण तत्र नुं प्राप्तः भवति, परन्तु जक्षित्यादिषु अन्तर्भावः भवति इति कृत्वा नाभ्यस्ताच्छतुः नैव, नाम जक्षित्यादेशट् इत्यनेन क्षन्तव्यः, अभ्यस्तसंज्ञा भवति, अतः नाभ्यस्ताच्छतुः इत्यनेन नुमः निषेधः भवति। तच्च व्याख्यात्रापि उच्यमानं वर्तते। दीधी वेवी इत्याभ्यां लटशत्रादेशे कृते शब्लुकी, नाम अदादिगणीयः धातुः अयम्, अतः शब्विकरणप्रत्ययः तर्लुकं प्राप्नोति। यणादेशः, नाम शब्लुकी सति यणादेशः अत्र भवति। सम्यक्।
कथयति अभ्यस्तत्वाच्च नुं न इति, नाम अभ्यस्तसंज्ञा अपि अत्र भवति, अतः अत्र नुं न भवति इति भावः। एवं किल। तर्हि कथम् एकमेकं रूपं दत्तं, दीध्यत् वेव्यत्, दीध्यत् दीध्यद् दीध्यतौ दीध्यतः, हे दीध्यत् हे दीध्यद्, दीध्यतं दीध्यता दीध्यते दीध्यतः दीध्यतः दीध्यति, एवं रूपाणि दीध्यत् शब्दस्य। एवं वेव्यत् वेव्यद्, हे वेव्यत् हे वेव्यद्, वेव्यतं वेव्यता वेव्यते वेव्यतः वेव्यतः वेव्यति इत्यादीनि च रूपाणि वेव्यत् शब्दस्य तकारान्तस्य ज्ञेयानि। लोके तु इमौ न व्यवह्रियेते, वेदे एव व्यवहारः अस्ति, सः विषयः इतोपि अग्रे वक्ष्यते। किञ्च दीधिवेवीटाम् इत्यस्मिन् सूत्रे अपि अनयोः तत्र पठनं क्रियते। तच्च अपि अनुपदमेव तिङन्ताधिकारे इतोपि स्फुटीभविष्यति। सम्यक्। कथयति इति तान्ताः, व्याख्याता कथयति, मूलेऽपि उच्यते इति तान्ताः, तकारान्ताः शब्दाः सम्पन्नतां गताः इत्यर्थः। सम्यक्। अग्रे उच्यते, किं कथयति, अथ पकारान्ताः निरूप्यन्ते। एवं खलु, कप छाटात्ता चाटात्तौ कप मध्ये यद्यपि अन्येपि वर्णाः सन्ति, चाटत चाटत कप चाटत कप छाटत चाटतौ, चकारानन्तरं तकारानन्तरं चाटतौ ककारः वर्तते, कप, ककारान्तेषु विशेषः न स्यात्, तथा ककारान्ताः न गृहीताः, पकारान्तान्नेव कथयन्नस्ति अग्रे। एवं किल। अस्तु, पकारान्तान् पश्यामः। अथ पकारान्ताः निरूप्यन्ते इति व्याख्यात्रा उद्घोषणं क्रियते। तत्र गुबिति एवं खलु, कथं पकारान्तशब्दः सिद्धो भवति तत् उच्यते। गुबूरक्षणे इति क्विपु आयादय आर्धधातुके वा इति वैकल्पिकत्वात् आयप्रत्ययो नेति भावः इति। एवं खलु। तत्र सूत्रमेव एकं वर्तते, किम्, आयादय आर्धधातुके वा, कोऽर्थः इति चेत् आर्धधातुकविषये आर्धधातुकविवक्षायाम् आयादयः प्रत्ययाः वा भवन्ति। आयादयः केचन प्रत्ययाः वर्तन्ते, ते अग्रे स्फुटाः भविष्यन्ति। गोप्ता, गोपयिता, अर्तिता इत्यादीनि तत्र रूपाणि भवन्ति। एवं खलु। तच्च तस्य सूत्रस्य पठनानन्तरम् इतोपि विषयः स्फुटी भविष्यति। नाम अत्र आयप्रत्ययः, आयादयः आर्धधातुके वा, नाम वैकल्पिकत्वात् आयप्रत्ययो नेति भावः। नाम आयप्रत्ययः विकल्पेन भवति, पक्षे न भवति, यस्मिन् पक्षे न भवति तस्मिन् पक्षे तत्र गुप् धातुः स्वीक्रियते, तस्मिन् पक्षे क्विप् भवति। तदेव कथ्यते गुपूरक्षणे क्विप्, नाम कर्तरिक्विप् अत्र विधीयते इति भावः। सम्यक्। तत्र रक्षणं यः करोति सः गुप् इति भवति। अग्रे गुभ्याम् इत्यादीनि रूपाणि वदिष्यति, तेषां विषये वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् नाम गुभ्याम् इत्यादीनि अपि च प्रथमादीनि यानि रूपाणि वर्तन्ते तानि अपि अत्र पठिष्यन्ते, तानि अग्रिमे पाठे द्रक्ष्यन्ते।
अद्य तावत् एतेषाम् ईषत् स्पर्शः एव न पकारान्तस्य किञ्चिदिव स्पर्शः अत्र कृतः अभूत्। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टाषष्टः पाठः, अष्टाषष्टितमो वा पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।